अभिवादये अहमस्मि मुनिराज पाठकः अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन् अथ वार्ताः पाकिस्तानीय सैन्य न्यायालयेन भारतीय नागरिकाय कुलभूषण जाधवाय मृत्युदण्डस्य निर्णयमभिलक्ष्य गतदिने गृहमन्त्रिणा राजनाथ सिंहेन विदेशमन्त्रिणा सुषमा स्वराजेण च प्रशासनस्य पक्षः प्रस्तुतः संसदः उभयोः सदनयोः प्रदत्ते वक्तव्ये विदेशमन्त्रिणा सुषमा स्वराजेण पाकिस्तानीय न्यायालयस्य निर्णयोऽयं पूर्वनियोजित हत्यारूपेण वर्णितः तथा उदीरितं यत् जाधवं विरुध्य किमपि प्रमाणजातं नैवास्ति लोकसभायां गृहमन्त्रिणा राजनाथ सिंहेन प्रोक्तं यत् जाधवाय न्यायप्रदानार्थं प्रशासनेन सर्वसंभवोपायाः विधास्यन्ते गृहमन्त्रिणा निगदितं यत् जाधव प्रकरणे विधेः न्यायस्य च मौलिकसिद्धान्तानां उल्लङ्घनं विहितमस्ति गतदिने संसदः भवन परिसरे भाजपा संसदीय दलोपवेशनम् अनुष्ठितम् प्रधानमन्त्रिणा संसदः आयव्ययपत्रकीयं सत्रं सफलं वर्णितम् तेन दलीय सांसदाः प्रोक्ताः यत् ते प्रशासनस्य वर्षत्रयस्य उपलब्धिभिः सह जनतानां मध्ये गच्छेयुः संसदः प्रवर्तमानसत्रे लोकसभया एकविंशति विधेयकानि राज्यसभया च चतुर्दश विधेयकानि अभ्युपगतानि यद्धि संसदि सांसदैः विहितं कार्यं प्रदर्शयति अस्मिन्नेव सत्रे वस्तु सेवाकर विधेयकम् अन्य पश्चवर्तिवर्गायोग विधेयं च सदृशानि महत्वपूर्णानि विधेयकानि अभ्युपगतानि केन्द्रीय मंत्री वेंकैया नायडुः सांसदान् व्यज्ञाप्य यत् प्रशासनस्य वर्षत्रयपूर्तिम् अभिलक्ष्य मई मासस्य चतुर्विंश दिवसात् मासावधिकः कार्यक्रमः समायोजयिष्यते लोकसभया अनुमोदने सहैव सप्तदशोत्तरद्विसहस्रतमवर्षीयं एड्स रोग निवारण विधेयकं सांसदाः अभ्युपगतम् विधेयकमिदं राज्यसभया पूर्वमेव अभ्युपगतम् विधेयकेस्मिन् रोगप्रतिरोधकक्षमतायुतानां विषाणूनां न्यूनतायाः विषये अथ च एड्स रोग निवारणार्थं विधीयमानानाम् उपायानां प्रावधानं विहितमस्ति विधेयकविषयिणीं परिचर्चां प्रत्युत्तरं स्वास्थ्यमन्त्री जेपी नड्डा व्यज्ञापयत् यत् विधेः उल्लङ्घनं कर्तॄन् विरुध्य अर्थदण्डस्य कारादण्डस्य च प्रावधानं विहितमस्ति राजधान्यां दिल्ल्यां समायोज्यमाना दिल्ली नगर निगम निर्वाचनात् पूर्वं आम आदमी पार्टी इति दलाय भूयोपेकः आघातः असमस्य एकेन न्यायालयेन दिल्ल्याः मुख्यमन्त्रिणे अरविन्द केजरीवालाय प्रतिभूतिरहितः निग्रहणादेशः प्रसारितोऽस्ति विगतवर्षे दिसम्बर मासीये पञ्चदश दिवसे प्रधानमन्त्रिणः नरेन्द्रमोदिनः उपाधिविषये तेन टिप्पणी विहिता आसीत् सम्प्रति धृतवार्ताः उत्तर प्रदेश मंत्रिमंडलस्य द्वितीय उपवेशने कतिपयाः महत्वपूर्णाः निर्णयाः विहिताः नगरेषु अहर्निशं ग्रामेषु च अष्टादश होरापर्यन्तं विद्युतापूर्त्यर्थं निर्णीतम् प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना सुमित्रा महाजनेन लिखितस्य मातोश्रीत्याख्यस्य पुस्तकस्य लोकार्पणं विहितम् पुस्तके अस्मिन् इन्दौरस्य महाराज्ञा अहिल्याबाई होल्करस्य जीवनवृत्तं प्रदर्शितमस्ति निर्वाचन आयोगेन श्रीनगर लोकसभा क्षेत्रस्य अष्टात्रिंशत् मतदान केन्द्रेषु पुनर्मतदानार्थम् आदिष्टम् एतेषु मतदान केन्द्रेषु अस्य मासस्य त्रयोदश दिवसे पुनर्मतदानम् अनुष्ठास्यते सार्वजनिक क्षेत्रेषु उत्कृष्ट प्रदर्शनार्थं राष्ट्रपतिना प्रणब मुखर्जिना गतदिने नवदिल्ल्यां समवायाः सम्मानिताः राष्ट्रपतिना प्रोक्तं यत् अखिलेऽपि विश्वे औद्योगिक क्षेत्रस्य सत्यपि मान्दे अस्माकं सार्वजनिक क्षेत्रीयैः समवायैः उत्कृष्ट प्रदर्शनं कृतम् व्यापारं भूयोपि सरलीकर्तुं सीबीडीटी इत्यनेन पैन इति स्थायी लेखा संख्यायाः एकस्मिन्नेव दिने प्रदानाय निगम विषयक मंत्रालयेन सह सन्धि विहितोऽस्ति प्रशासनस्य अनेन पदक्षेपेन विश्वबैंकस्य मानांकी परिष्कारः भविष्यति केन्द्रीयान्वीक्षण विभागेन दिल्ल्याः स्वास्थ्य मन्त्रिणं सत्येन्द्र जैनं विरुध्य तथोक्त धनशोधन प्रकरणे प्राथमिकान्वीक्षणार्थम् आदिष्टम् जैनस्य चतुर्भिः समवायैः विगतेषु षड् वर्षेषु एकोनचत्वारिंशत् लक्षाधिक षोडश कोटि रूप्यकाणां धनशोधनं कृतम् दिल्ली उच्च न्यायालयेन हरियाणा राज्यस्य पूर्व मुख्यमन्त्रिणः ओम प्रकाश चौटाला इत्यस्य पेरोल इति कारावकाश याचिका निराकृता स्वीय पौत्रस्य दुष्यन्तस्य विवाहे सम्मिलितुं तेन याचिका प्रस्तुता आसीत् मध्य प्रदेश प्रशासनेन मई मासस्य प्रथम दिवसात् प्लास्टिक स्यूताः प्रतिबंधिताः वर्षेऽस्मिन् गणतंत्र दिवसावसरे मुख्यमन्त्रिणा शिवराज सिंह चौहानेन विषयेऽस्मिन् घोषणा विहिता आसीत् तुर्की देशस्य दियार कबीर स्थले आरक्षि मुख्यालये दुरापन्नेन विस्फोटेन एकः जनः मृतः कतिपये च व्रणिताः घटनायाः अन्वीक्षणं विधीयते मलेशियायाः इपोह नगरे समायोज्यमानस्य अजलम शाह हॉकी चषक स्पर्धायाः कृते भारतीय दलनायकः श्रीजेशः भविष्यति
स्पर्धेयम् अस्य मासस्य 29 दिवसात् प्रारप्स्यते। वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।